ओम नमो भगवते तुलबल नाना नाना महापाशुपतालायुबल विकरजनायना सर्वांग सर्वांगताय सर्व न चय प्रख्याय शमशान वेताल प्रजा सर्विघ्न निक्रतन प्रदाय भक्ताकंपिने असंख्य वक्त्र। भुजपादाय तस्मिन् सिद्धाय वेतालत्रिवादिने शाकिनी क्षोभजनकाय व्याधि निग्रहणकारिणे पापभञ्जनाय सूर्यसोमाग्नेत्राय विष्णुकवचाय खड्गवज्रहस्ताय यमदण्डवरुणपाशाय रुद्रशूलाय ज्वलजिह्वाय सर्वरोगविद्रावणाय अनुग्रानिहकारिणे दुष्टनागक्षयकारिणे ओणपिंगाल फट फट वज्रहस्ताय फट शक्तय फट दंडा फट यमाय फट खड्गाय फट न फट वरुणाय फट वज्राय फट पाशाय फट ध्वजाय फट अंकुशाय फट गदाय फट कुबेराय फट त्रिशूलाय फट मुद्गराय फट चक्राय फट फट नागास्त्राय फट ईशानाय फट केचराय फट मुण्डाय फटमुण्डास्त्राय फट काला कालास्त्राय फट फट फटुरिक्षास्त्राय फट ब्रह्मस्त्राय फट शस्तस्त्राय फट गणास्त्राय फट सिद्धाय फट पिलिपिच्छाय फट गन्धर्वास्त्राय फट पूर्वास्त्राय फट दक्षिणास्त्रायफट वामस्त्रायफट पश्चिमस्त्रायफट मन्त्रस्त्रायफट शाकिन्यस्त्रायफट योगिन्यस्त्रायफट दण्डास्त्रायफट महादण्डाय फट अमोरस्त्रायफट शिवास्त्राय फट ईशानस्त्रायफट पुरुषास्त्राय फट अघोरास्त्राय फट सजोजास्त्राय फट हृदयस्त्राय फट महास्त्राय फट गरुडास्त्राय फट राक्षसास्त्राय फट दानवस्त्राय फट क्षौं नारसिंहस्त्राय फट त्वष्ट्राक्षाय फट सर्वास्त्राय फट नमः फट वः फट पह फट पह फट महफट श्रीफट पे फट भुव सत्यं फट सर्वलोकफट सर्वपाताल फट सर्व तत्रफ सर्वप्राणफट सर्वनाडीफट सर्वकारणफट सर्वधेवफट ह्रीं फट श्रीं फटूं फट श्रीं फट स्वां फटलां फट वैराग्यफट महास्त्राजफट कामस्त्राज फट क्षेत्रपास्त्राजफट हुङ्करस्त्राजफट भास्करस्त्राज फट